नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदीं। ह्यः एद धातोः लट्लकारे अस्माभिः रूपाणि दृष्टानि। अद्य लिट्लकारे सूत्राणि एवं लिट्लकारे कानिचन रूपाणि दृष्टव्यानि सन्ति। लिट्लकार विधायकं सूत्रं सर्वं अस्माभिः भूधातु बभूव इति रूपसाधनावसरे दृष्टमस्ति। अत्र अनेकानि सूत्राणि आगच्छन्ति, तानि सर्वाण्यपि पूर्वम् अस्माभिः पठितानि, क्वचित् न पठितान्यपि सन्ति। तत्र तत्र पश्यामः। सम्प्रति इजादेश्च गुरुमतो अनृच्छः इति सूत्रम्। इजादेः च गुरुमतः अनृच्छः इति पदच्छेदः, त्रिपदं चतुष्पदं सूत्रम्। इजादेः इति इजादि इति शब्दस्य षष्ठी विभक्ति एकवचनं, च इति अव्ययम्, गुरुमतः इत्यपि षष्ठी विभक्ति एकवचनम्, अनृच्छः इति पञ्चमी विभक्ति एकवचनम्। इच् नाम प्रत्याहारः। इच् प्रत्याहारे ई उ रु लृ ए ओ ऐ औ इति एते वर्णाः सन्ति। इच् आदिः यस्य सः इजादिः, तस्य इजादेः इति। गुरुः अस्य अस्ति इति गुरुमान्, तस्य गुरुमतः, तदस्यास्त्यस्मिन्ति मतुप् इति सूत्रेण मतुप् प्रत्ययः गुरुमतः। न ऋच्छः अनृच्छः नाम न ऋच्छ अनृच्छ तस्मात् अनृच्छः, नञ् इति सूत्रेण नञ् तत्पुरुषसमासः। धातोरेकाचो हलादेः क्रियासमभिहारे यङ् इति सूत्रात् धातोः इति प्रथमाविभक्त्यन्ततया विपरिणमय अनुवर्तते। कास् प्रत्ययाद् आममन्त्रे लिटि इति सूत्रात् आम् इति, तदनन्तरं लिटि इति च अनुवर्तते। आमिति प्रथमान्तं, लिटि इति सप्तम्यन्तम्। एवञ्च इजादेश्च गुरुमतो नृच्छः इति सूत्रस्य अर्थः इत्थं फलति। इजादिः यः धातुः गुरुमान्, ऋच्छत्यन्यः, ततः परस्य आं स्या लिटि इति। धातुः इजादिः स्यात्, एवं सः गुरुमान् स्यात्, एवम् उरुच्छ भिन्नः धातुः स्यात्, तथा अस्ति चेत् धातोः परे आम् भवति लिट्लकारे, लिटिपरे, धातोः परे आम्, परे लिट् अस्ति चेत्। आम् इत्यस्य मकारस्य इत्संज्ञा न भवति। एतत् सर्वम् अग्रिमग्रन्थे विस्तृततया विचारितमस्ति, अत्र अनपेक्षितम्। एध इति धातुः इजादिः वर्तते। एध इत्यत्र एकारः इच् प्रत्याहारे वर्तते, आदौ एकारः अस्ति, इच् अस्ति, अतः ह्रस्वं लघु संयोगे गुरु दीर्घञ्च, दीर्घञ्च इति सूत्रेण एकारस्य दीर्घसंज्ञा अस्ति, अतः गुरुसंज्ञा विधीयते, अतः एध इति धातुः गुरुमान् वर्तते। अतः एध धातोः लिट्लकारे परोक्षे लिट् इति सूत्रेण अनुबन्धलोपे एध लु इति स्थिते, इजादेश्च गुरुमतो नृच्छः इति सूत्रेण आम् प्रत्ययः एध आम् लु इति अस्ति। इदानीम् अत्र आम् प्रत्ययवत् क्रञोनुप्रयोगस्य इति अपरं सूत्रम्। आम् प्रत्ययवत् क्रञः अनुप्रयोगस्य इति त्रिपदं सूत्रम्। आम् प्रत्ययवत् इति अव्ययम्, क्रञः इति क्रिञ् इत्यस्य षष्ठी विभक्ति एकवचनम्, अनुप्रयोगस्य इत्यपि षष्ठी विभक्ति एकवचनम्। आम् प्रत्ययः यस्मात् इति आम् प्रत्ययः, अत्र अतद्गुणसंविज्ञानः बहुव्रीहि समासः। तद्गुणसंविज्ञानः अतद्गुणसंविज्ञानः इति बहुव्रीहिः द्विधा वर्तते। तद्गुणसंविज्ञानः इत्युक्ते यत्र समासः उच्यते, समासवाक्ये द्वयोः प्राधान्यम् अस्ति, तदानीं तद्गुणसंविज्ञानः बहुव्रीहि। यदि समासघटकवाक्ययोः द्वयोः पदयोः प्राशस्त्यं नास्ति, तदा सः अतद्गुणसंविज्ञानः बहुव्रीहिः इति कथ्यते। उदाहरणार्थं दृष्टसागरमानय इति, सागरः दृष्टः येन, सः दृष्टसागरः, सः दृष्ट तम् आनय, दृष्टसागरमानय।
अत्र आनयन रूप क्रियायां न सागरस्य न दृष्टा इति पदस्य वा अन्वयः भवति, किन्तु सागरः येन दृष्टः तस्य व्यक्तेः आनयनं भवति। एतत् अतद्गुणसंज्ञानस्य बहुव्रीहेः उदाहरणं। तद्गुणसंज्ञानस्य बहुव्रीहेः उदाहरणं लोहितोष्णेषा ऋत्विजः प्रचरन्ति इति, अथवा पीताम्बरः पीताम्बरमानया पीतम् अम्बरं यस्य सः, पीतं वस्त्रं यस्य सः सः पीताम्बरः तमानया इत्युक्ते अत्र पीत अम्बर वस्त्रसहितपुरुषस्य आनयनं भवति। अथवा लोहितोष्णेषा ऋत्विजः प्रचरन्ति, लोहिताः उष्णेषाः येषां ते लोहितोष्णेषाः ऋत्विजः ते प्रचरन्ति इत्यत्र अत्र पश्यतु एतत् तद्गुणसंज्ञानबहुव्रीहिः लोहित उष्णिष इत्येतयोः द्वयोः पदयोरपि प्राधान्यमस्ति। तद्वत् प्रकृते आम् प्रत्ययः यस्मात् इति सः आम् प्रत्ययः, अत्र आम् इत्यस्य वा प्रत्यय इत्यस्य वा प्राशस्त्यं नास्ति। अतद्गुणसंज्ञानः बहुव्रीहि समासः आम् प्रत्ययेन तुल्यम् इति आम् प्रत्ययवत्, आम् प्रत्ययवत् क्रञोनुप्रयोगस्य इत्यत्र आम् प्रत्ययवत् एतदव्ययम्। प्रयोगम् अनुसृत्य भवति इति अनुप्रयोगः, तस्य अनुप्रयोगस्य अनुदात्तङितात्मनेपदमिति सूत्रात् आत्मनेपदमिति अनुवर्तते, अनेन सूत्रेण आत्मनेपदसंज्ञा विधीयते। आम् प्रत्ययः यस्मात् इति अतद्गुणसंज्ञानो बहुव्रीहिः, आम् प्रकृत्यातुल्यम् अनुप्रयुज्यमानात् क्रञोऽपि आत्मनेपदं स्यात्। आम् प्रकृत्यातुल्यम् आम् एध् आम् इत्यत्र आमिति प्रत्ययः एधिति प्रकृतिः, आमः प्रकृतिः एधिति, आम् प्रकृत्यातुल्यम् अनुप्रयुज्यमानात् अग्रे क्रञ्चानुप्रयुज्यते लिटि इति लिट् लकारसहित कृ भू अस् इति त्रयाणां धातूनाम् अनुप्रयोगः क्रियते। तत्र आम् प्रकृत्यातुल्यम् अनुप्रयुज्यमानात् कृञः अपि आत्मनेपदं स्यात्, कृ धातोः आत्मनेपदसंज्ञा अनेन विधीयते। पश्यतु एध् आम् लु इति स्थिते एध् लिट् एध् लु एध् आम् लु इजादिश्च इति, अयम् इजादिः गुरुमान् अतः आम् आमः इति एकं सूत्रमस्ति, आमः परस्य लेर् लुक् स्यात् इति लकारस्य लुक् एध् आम् इति जातम्। इदानीं क्रञ्चानुप्रयुज्यते लिटि इति एकं सूत्रमस्ति, क्रञ्चानुप्रयुज्यते लिटि आमन्तात् लिट् पराः क्रभ्वस्तेः अनुप्रयुज्यन्ते इति लिट् लकारसहित कृधातुः लिट् लकारपरक भूधातुः लिट् लकारसहित असधातुः अनुप्रयोगः भवति एधाम् इत्यस्मात्। प्रकृते अनुबन्धलोपे एध् आम् कृलु इति स्थिते इदानीम् एध् धातुः अनुदात्तङितात्मनेपदमित्यनेन आत्मनेपदि, कृ लिट् इति इदम् इदानीं प्रक्रिया पृथक् कृ ल इति वर्तते, लु स्थाने इदानीं परस्मैपदं भवति वा आत्मनेपदं भवति वा इति चेत् अयं क्रि दुक्रि इति ञित्, अतः स्वरितञतः कृत्रभिप्राये क्रियाफले इति सूत्रेण एतद्धातुनिष्ठफलं यदि आत्मगामिनी आत्मनेपदं परगामिनी परस्मैपदं प्राप्नोति। एवं प्राप्ते अत्र नित्यं परस्मैपदमेव भवतु इत्येतदर्थम् इदम् आरभ्यते आम् प्रत्ययवत् क्रञोनुप्रयोगस्य। आम् प्रत्ययः यस्मात् एतद्धातोः आम् प्रकृत्यातुल्यम् आम् प्रकृत्यातुल्यम् कृधातोरपि आत्मनेपदं भवति, आम् प्रकृति आम् प्रकृतिः एतद्धातुः तदात्मनेपदे अस्ति अतः कृधातुः अपि आत्मनेपदे भवति एधाम् कृत इति जातम्। इदानीम् लिटस्तझयोरेशिरेच् इति एकं सूत्रमस्ति, लिटः तझयोः एशिरेच् इति पदच्छेदः त्रिपदं सूत्रं, लिटः इति लिट् इति शब्दस्य षष्ठीविभक्ति एकवचनं, तझयोः इत्यपि षष्ठीविभक्ति द्विवचनं, तश्च झश्च तझौ तयोः तझयोः इति इत्रेत्रयोगद्वन्द्वसमासः। एश्च इरेच्च एशिरेच् इति समाहारद्वन्द्वः, एश् इति इरेच् इति, एवञ्च सूत्रार्थः लिडादेशयोः तझयोः एश् इरेच् इति एतौ आदेशौ स्तः, ल स्थाने यः आदेशः आगतः त इति तस्य त इत्यस्य स्थाने एश् एवम् एश् इति इरेच्
झस्ताने इरेच इति आदेशः भवति। प्रकृते त वर्तते अतः त स्थाने इरेच अग्रे वक्षते एधाम कृता इति अस्ति। इदानीं लिटि धातोर अनभ्यासस्य लिटि परे अनभ्यास धातो व्यवस्था धातोः एकाचः प्रथमः प्रथमस्य द्वेस्तः आदिभूतात् अचः परस्य तु द्वितीयस्य इति कृ इत्यस्य द्वित्वम् एधाम कृ कृता इति जातम्। इदानीं उरत् अभ्यासर्वर्णस्य अत् स्यात् प्रत्यये परे इति अभ्यासर्वर्णः वर्तते तस्य अकारे उरण्डर्परः इत्यनेन रपरः सम्भवति एधाम कर कृ ता। हलादिशेषः अभ्यासस्य आदिः हल् दिश्यते अन्ये हलो लुप्यन्ते एधाम का कृता। अभ्यासे चर्चा अभ्यासे झलाम चरः स्युः प्रकृतिजराम प्रकृतिजरः प्रकृतिजशाम प्रकृतिजशः इति ककारस्य चकारः ककारस्य चकारः न अत्र कुहोश्चुः इति वक्तव्यं। कुहोः अभ्यासकवर्गः कारयोः चवर्गादेशः स्यात् इति ककारस्य चकारः एधाम च कृता अभ्यासे चर्चा इति चकारस्य चकारः एव आदेशः। एधाम च कृ इति अस्ति त इति अस्ति एष इति आदेशः एष षित् अतः षित्वात् अनेकाशित् सर्वस्य इत्यनेन एकारः त इति संपूर्णस्य स्थाने आदेशः भवति। एधाम च कृ ए इति लिटस्तझयोरेषिरेच् इति सूत्रेण एधाम चाकृ ए। इदानीं कृ ए इत्यत्र इको इणचि इत्यनेन इणादेशे एधाम चक्रे मेलने एधाम चक्रे। नश्चापदान्तस्य झलि नस्य मस्य च पदान्तस्य झलि अनुस्वारः स्यात् इति अनुस्वारः अनुस्वारस्य परसवर्णः इत्यनेन परसवर्णः चकारस्य तालुस्थानत्वात् परसवर्णः अपि अनुस्वारस्य नासिकास्थानत्वात् परसवर्णः नासिकास्थानः स्थानिकः नकारः आदेशः भवति एधां चक्रे इति। एदवृद्धौ इति धातोः लिट्लकारे प्रथमपुरुष द्विवचनविवक्षायाम् एध लिट् परोक्षे लिट् अनुबन्धलोपे एधल् इज अयम् इजादिः गुरुमान् अतः इजादेश्च गुरुमतो नृच्छः इत्यनेन आम् प्रत्ययः एध आम् लु इति जातम्। आमः आमः परस्य लेर्लुक् आमस्ति ततः परः परे लु अस्ति अतः तस्य लुक् एध आमिति जातम्। इदानीं क्रञ्चानुप्रयुज्यते लिटि आमन्तात् लिट् प्रा लिट् परः कृभ्वस्तयः अनुप्रयुज्यन्ते इति लिट् परककृ धातोः अनुप्रयोगः एध आम कृ लिट् अनुबन्धलोपे एध आम कृ लु एधां कृ लु इति अस्ति। लस्य इत्यधिकृत्य तिप्तश्चित्यनेन द्विवचनविवक्षायाम् आम् प्रत्ययवत्कृञोनुप्रयोगस्य इत्यनेन आत्मनेपदबोधकः आतामिति प्रत्ययः एधाम् कृ आताम्। इदानीं लिटि धातोरनुभ्यासस्य इत्यनेन धातोः द्वित्वम् एधाम् कृ कृ आताम् उरत् अभ्यासर्वर्णस्य अस्यात् प्रत्यये परे एधाम् स च उरण्डर्परः इत्यनेन रपरस्सम्भवति एधाम् कर् कृ आताम्। हलादिशेषः एधाम् क कृ आताम्। इदानीं कुहोश्चुः अभ्यासे कवर्गः कारयोः चवर्गादेशः स्यात् इति ककारस्य चकारे एधां चकृ आताम् अभ्यासे चर्चा इति चकारस्य चकारः एव एधां चकृ आताम् इकोयणचि कृ आताम् इत्यत्र इकोयणचि इत्यनेन अणादेशे क्राताम् इति जातम् एधां च क्राताम्। इदानीं टितात्मनेपदानां टेरे इत्यनेन आम् इत्यस्य आम् इत्यस्य टिसंज्ञा वर्तते अतः तस्य एत्वे क्राते इति भवति एधां च क्राते। इदानीं मकारस्य नश्चापदान्तस्य झलि इत्यनेन अनुस्वारः अनुस्वारस्य परसवर्णः इत्यनेन परसवर्णः ञकारः अनुस्वारस्य नासिकास्थानत्वात् परसवर्णः अपि आदेशः नासिकास्थानविशिष्टः इव आगच्छति ञकारः एधां चक्राते। अग्रे एध रुद्धौ इति धातोः लिट्लकारे प्रथमपुरुष बहुवचनविवक्षायां परोक्षे लिट् एध लिट् एधल् इजादिश्च गुरुमतो नृच्छः इत्यनेन आम् एध आम् ल आमः आमः परस्य लेर्लुक् स्यात् इति लुक् एध आम् क्रञ्चानुप्रयुज्यते लिटि इत्यनेन लिट् परक कृ धातोः अनुप्रयोगः एध आम् कृ लिट् अनुबन्धलोपे एध आम् कृ लु। लस्यत्यधिकृत्य तिप्तश्चेति सूत्रेण झ इति प्रत्ययः आम् प्रत्ययवत्कृञोनुप्रयोगस्य आम् प्रत्ययः यस्मात् प्रकृतिभूतात् ततः
क्रञः आत्मनेपदं स्यात् इति आत्मनेपदं भवति एधां कृझा लिटि धातुरनभ्यासस्य इत्यनेन धातोः द्वित्वम् एधां कृकृझा उरत अभ्यासवर्णस्य अर्चात् प्रत्यये परे एधां करकृझा अलादिशेषः एधां ककृझा कुहोश्चुः अभ्यास कवर्गकारयोः चवर्गादेशः स्यात् इति चकारः एधां चकृझा अभ्यासे चर्चा इति चकारस्य चकार एव इदानीं लिटस्तझयोरेशिरेच् इति सूत्रेण झ इत्यस्य इरेच् इति आदेशः चकारस्य हलन्त्यं तस्य लोपः इरेच् अवशिष्यते एधां च कृ इरे इको इणचि इत्यनेन ऋकार इकारयोः इणादेशे रेफे मेलने एधां च क्रिरे इति जातम् इदानीं मकारस्य नश्चापदान्तस्य झलि इत्यनेन अनुस्वारे अनुस्वारस्य परसवर्णः इत्यनेन परसवर्णः ञकारे परसवर्णे ञकारे एधां चक्रिरे इति रूपं सिद्ध्यति स्थितात्मनेपदानां टेरेति एत्वं पर्जन्यलक्षणप्रवृत्तिः इति न्यायेन भवति ग्रहकार्यम् इजादेश्च गुरुमतोन्द्रच्छः इति सूत्रं यथा ग्रन्थं व्याख्याता लिटस्तझयोरेशिरेच् इति सूत्रस्य अर्थं विवृणुता आम् प्रत्ययवत् डैश डैश सूत्रं पूरयता एधाञ्चक्रे इति रूपं साधयता एधाञ्चक्रिरे इति रूपञ्च साधयता नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्।